यत्तत् प्रवक्ष्यामि यद् यत ज्ञात्वामृतमश्नुते अनादिमत्परम् ब्रह्म न सत्तन्नासदुच्यते ज्ञेयं यत् तत् प्रवक्ष्यामि यत् ज्ञात्वा अमृतम् अनादिमत् परं ब्रह्मा न सत् तत् न असत् उच्यते ज्ञेयै यत्तत् प्रवक्ष्यामि ज्ञेयै प्रवक्ष्यामि यज्ञात्वामृतमश्नुते यज्ञात्वामृतमश्नुते न सप्तन्नासदुच्यते न सन्नासदुच्यते ज्ञेयै यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नते तत् प्रवक्ष्यामि मृतमश्नुते अनादिमत्परम् ब्रह्म सत्तन्नासदुच्यते अनादिमत्परं ब्रह्म न सत् तन्नासदुच्यते ज्ञेयै यत्तत् प्रवक्ष्यामि मृतमश्नुते अनादिमत्परं ब्रह्म न सत्तं नासदुच्यते यत्तत् प्रवक्ष्यामि अनादिमत्परं अना ब्रह्म न सत्तं